इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अरहं वं मम हं शं तं पं वं वं मं मम हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमरते भगवते श्रीमते पवित्रतल्यनचति स्वा तीर्थोत्तम भवै नीरै क्षीरवादरूपकै स्नप्यामि सुजन्मात्तान् जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति सा। सकल भुवननाथं तव जनेन्द्रं सुरेन्द्रै रविष्माप्तं स्नातकं स्नाप्य यद्विष्मानन्दना प्रदातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरांतान जलिन स्नापमिते स्वाहा। इमरं स्वेद्रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं मलमूत्रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं हित्वित वचन सहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं अतुलबल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं श्वेत रक्त विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं सम चतुर्थ संस्थान विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं वज्र विषम नारद सहनन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं सुवीक्षिता विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं आकाश गमन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं चतुर्मुख विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं दयादृष्टि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं उपसर्ग रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं कबलाहार रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं संपूर्ण कला विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं नक्केश वृद्धि रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं अपलक दृष्टि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं छाया रहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। भाषा विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं मैत्री भाव विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं दिशा निर्मलता विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं निर्मल आकाश विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं सर्व ऋतु फलित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं निर्मल भूमि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं स्वर्ण कमल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं सुगंधित पवन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं जयध्वनि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं गंधोदक वृष्टि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं कंटक भूरहित विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं पंच अस्सर विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं धर्म चक्र विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं अष्टमंगल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं अशोक वृक्ष विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं सिंहासन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीमरं भामंडल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं छत्रत्रय विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं चतुष्षष्टि चामर विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं पुष्प वृष्टि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं दुन्दुभि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीमरं दिव्य ध्वनि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। ॐ ह्रीम अनंत ज्ञान विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय जलन नमः। शुभामते स्वाहा। आगे बढ़े दर्शन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीम अनंत सुख विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीम अनंत बल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलन शुभामते स्वाहा। ॐ ह्रीम अवधि ज्ञान बुद्धि श्री मनीष्वितनाथ। मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम मने परे ज्ञान बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम केवल ज्ञान बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम बीज बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम कोश ओम ह्रीं अरम पदानुष्ठान बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम सभिन्न स्रोतत्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दूर स्वादित्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दूर श्रवणत्व बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिनेन्द्राय नमः। स्वंति स्वाहा। ओम ह्रीं अरम दस पूर्वित बुद्धि ऋद्धिक श्री मुनिश्वतनाथ जिन अरम स्वेद्रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम मलमूत्र रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम हितवित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम अतुलबल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जननी नमः। स्वंति स्वाहा। ओम ह्रीं अरम श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम सम चतुर्थ संस्थान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम वज्र विषम नारद सहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम सुविक्षिता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जननी नमः। स्वंति स्वाहा। ओम ह्रीं अरम चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जननी नमः। स्वंति स्वाहा। ओम ह्रीं अरम कबलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ओम ह्रीं अरम संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जननी स्वंति स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडे खंडे जय जय दय दय पच पच पाचय पाचय। ओम नमो अरम झम झीं छीं हम शा झम वम ह्रा या शा छां छीं छूं छे छै छों छों छं छा छीं राम ह्रीं ह्रूं ह्रीं ह्रौ ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो ऋते भगवते श्रीमते ठाठा। अस्माकं भारतवर्ष में जितने आचार्य मुनि आर्य छुल्लक छुलिका से समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यार्थम सर्वार्थम श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठी विमल चंद जी, वंदना जी, नितेश जी, नियति जी, निमित्त जी, रमनी जी, शिल्पा जी, नमन जी, नयन जी, पुलक जी, वर्धन जी, जयश्री जी, समस्त इंदौर पुणे परिवार के लिए मंगल। प्रिया जैन स्वास्थ्यावतम समस्त प्रकार के रोग प्रिया जी के लिए बहुत बहुत मंगलमय शुभकामना। अरविंद जी, बपीता जी, अंकुर जी, अंकुश जी, दिल्ली परिवार के लिए मंगल। प्रिया जी के लिए बहुत बहुत मंगल। धर्मेंद्र कुमार जी, श्रीमती मिथिलेश जी, गौरव जी, नेहा जी, एकाग्र जी, आशीष जी, आरती जी, सर्वज्ञ जी, शुभांगी जी, गुड़गांव परिवार शुभकामना। श्रेष्ठ श्रीमती अमित जी, श्रीमती संजू जी, तनिष जी, पीयूष जी, आशा जी, किशनगढ़ परिवार के शुभकामना। श्रेष्ठी जयकुमार जी, राजकुमार जी, जनेश जी, अनिल जी, राजेश जी, मनीष जी, पीयूष जी, समस्त जामनेर परिवार के लिए बहुत बहुत मंगलमय। मेरू जी, समस्त परिवार के लिए गुना के लिए परिवार शुभकामना। श्रेष्ठी चिंतामणि जी, संजय जी, सीमा जी, रुचिका जी, चर्चित जी, पहाड़िया परिवार किशनगढ़ के लिए मंगल। श्रेष्ठी प्रेमचंद जी, श्रीमती गेंदाबाई जी, संजय जी, मोनिका जी, सौम्या जी, अक्षत जी, क्षितिज जी, अजीत जी, सुलेखा जी, सुमित्री रानी जी, समस्त परिवार सिलवानी के लिए बहुत बहुत मंगल। श्रेष्ठी विजय कुमार जी, सुषमा जी, विकास जी, संगीता जी, वैदिक जी, वीर जी, नेहा जी, विदिशा परिवार श्री अंबुज जी, श्रीमती संगीता जबरल जी, तनिष्का जी, रितिका जी, अंशुल जी, शिकोहावत परिवार के सचिन जी, राखी जी, अर्नव जी, अनिका जी जैन, शिकोहावत परिवार के श्रेष्ठ मुकेश जी, दीपिका जी, रामचंद जी, दशो जी, खूबचंद जी, नशा जी, विजय जी, सीमा जी, मृदुल जी, लोकेश जी, वैभवी जी, दमोह परिवार श्रेष्ठी मनीष जी, कीर्ति जी, संतोष जी, सुनीता जी, कनक जी, माही जी, हितेश जी, झांसी परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी प्रभात जी, लता जी, सचिन जी, निकिता जी, विद्यान जी, विशुद्धि आगरा परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी उमेश जी, सारिका जी, उदित जी, सैम जी, दिल्ली परिवार श्रेष्ठी अभय कुमार जी, श्रीमती निर्मल जी, नंदिनी जी, सौरभ जी, मेरठ परिवार पूजा के MS रोग निवारणार्थम ठीक पूजा के लिए बहुत बहुत मंगल से मेरठ निवासना। श्रेष्ठी श्रीमान धनवंत जी, श्रीमती संगीता जी, सौरभ जी, श्रीमती स्नेहा जी, लब्धि जी, गणमुक्तेश्वर परिवार लब्ध परिवार के लिए शुभकामना। श्रीमती नीता जी, प्रियांक जी, श्रीमती अमिता जी संभव के समस्त प्रकार की विघ्न निवारणार्थम, शीघ्र स्वास्थ्यार्थम, समस्त प्रकार के रोग निवारणार्थम अहमदाबाद निवास ब्रह्मचारी सुनील भैया, ब्रह्मचारी जय भैया परिवार की शुभकामना। सिद्धार्थ जी, मीनल जी, श्रेया जी, श्रेणी जी USA निवासना, प्यारी देवी जी, शंकुतला देवी जी, सौरभ जी, जूही जी, नवधा जी, गंगवाल परिवार किशनगढ़ शुभकामना। डॉक्टर स्वाति जी, ज्योति जी, करण जी जैन, राजकुमार जैन जबलपुर निवासना, श्रीमती सुशीला जी, नेमीचंद जी, संगीता जी, राजेश जी, अर्जित जी, अर्पित जी, अदिता जी, समस्त चंद्र वस्त्रालय परिवार ललितपुर निवासना, मोहनलाल जी, प्रदीप कुमार जी, सेठी परिवार सेठी एंड सन्स गुवाहाटी निवासना, शिखरचंद जी, सुशील जी, अंजना जी, नारायण जी, शुभम जी, श्रद्धा जी, राजा जी, मोंटी जी, नेहा जी, ललितपुर तालवरहेट परिवार निवासना, कुलदीप जी एवं दीप्ति की विवाह वर्षगांठ की बहुत बहुत मंगल शुभकामना। उपलब्ध हुकमचंद जी जैन, चंद्रप्रभा जी, प्रदीप जी, रेणु जी, देविक जी, कनक जी, ऋषिका जी, दीवा जी, समस्त परिवार गुड़गांव हरियाणा निवासना, श्री शांति भट्टारक पाद्म प्रसादा सद्धर्म श्री बला युवारोग्य ऐश्वर्य वृद्धिरस्तु सद्धर्म स्वस्ति परस्वर्गा प्रसंतुना। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंत भगवंत सर्वज्ञ परमंगलम दया समस्त शांति परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् वासितंकराय श्रीमद रत्नातर रूपाय दिव्य तेज मूर्ते प्रभा मंडल मंडिताय द्वादश गण सहिताय अनंत चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्य शोभिताय दोष रहिताय षट गुण सहिताय परमेष्टि परम पविताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमय व्याप्त अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन भी सुखदाय तेलुगु शंकराय सत्य ज्ञानाय ब्रह्मणत भरत फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोपसर्ग विनाशनाय घाती कर्म शंकराय अजराय अस्माकम श्रावक श्रेष्ठ विमल चंद जी, बंदना नितेश जी, नियति जी, निमित जी, नमनी जी, शिल्पा जी, नमन जी, नयन जी, पुलक वर्धन जी, जयश्री जी, इंदौर परिवार के लिए बहुत बहुत मंगल शुभकामना। प्रिया जैन स्वास्थ्य लाभार्थम समस्त प्रकार के रोग प्रिया के लिए बहुत बहुत मंगलमय शुभकामना। अरविंद जी, बपीता जी, अंकुर जी, अंकुश जी, दिल्ली परिवार के लिए बहुत बहुत मंगल से धर्मेंद्र कुमार जी, श्रीमती मिथिलेश जी, गौरव जी, नेहा जी, एकाग्र जी, आशीष जी, आतिश जी, सर्वज्ञ जी, शुभांग जी, गुड़गांव परिवार श्रेष्ठ श्रीमती श्रीमान अमित जी, श्रीमती संजू जी, तनिष जी, पीयूष जी, आशा जी, किशनगढ़ परिवार की शुभकामना। श्री श्री जयकुमार जी, राजकुमार जी, जनेश जी, अनिल जी, राजेश जी, मनीष जी, पीयूष जी, मेरू जी, जामनेर गुना परिवार की शुभकामना। श्री चिंतामणि जी, संजय जी, सीमा जी, रुचिका जी, चर्ची जी, पहाड़ी परिवार किशनगढ़ की शुभकामना। श्रेष्ठ प्रेमचंद जी, श्रीमती गंधा देवी जी, संजय जी, मोनिका जी, सौम्या जी, अक्षय जी, क्षितिज जी, अजित जी, सुलेखा जी, सुमित जी, रानी जी, समस्त सिलवानी परिवार के लिए मंगल श्रेष्ठी विजय कुमार जी, सुषमा जी, विकास जी, संगीता जी, वैदिक जी, वीर जी, नेहा जी, विदिशा परिवार, अंबुज जी, श्रीमती संगीता जी, अविरल जी, तनिष्का जी, रितिका जी, अंशुल जी, सुखावत परिवार के मंगल श्रेष्ठी सचिन जी, राखी जी, अन्ना जी, अनिका जी जैन, शिकोहत परिवार श्रीमान मनीष जी, श्रीमती कीर्ति जी, श्रीमान संतोष जी, श्रीमती सुनीता जी, कनक जी, माही जी, हितेश जी, झांसी परिवार शुभकामना। श्रेष्ठ मुकेश जी, दीपिका जी, रामचंद जी, दशोदा जी, खूबचंद जी, निशा जी, विजय जी, सीमा जी, मृदुल जी, लोकेश जी, वैभव जी, दमोह परिवार शुभकामना। श्रेष्ठ प्रभात जी, लता जी, सचिन जी, निकिता जी, विद्यान जी, विशुद्धि जी, आगरा परिवार के लिए मंगल शुभकामना। श्रेष्ठ धनवंत जी, श्रीमती संगीता जी, सौरभ जी, श्रीमती स्नेहा जी, लब्धि जी, परिवार गणमुक्तेश्वर शुभकामना। श्रीमती नीता जी, प्रियांक जी, श्रीमती अमिता जी, संभव के समस्त प्रकार की विघ्न बाधा रोग निवारण मंगल अभय कुमार जी, श्रीमती निर्मल जी, नंदिनी जी, सौरभ जी, पूजा जी, पूजा के लिए MS रोग निवारण मेरठ निवासन बहुत बहुत शुभकामना। श्रेष्ठ उमेश जी, सारिका जी, उदित जी, संयम जी, दिल्ली परिवार के लिए मंगल। श्रेष्ठ चमन कुमार जी, बबीता जी, आकाश जी, श्रुति जी, अतिथि चेतन जी, कोलकाता परिवार के लिए बहुत बहुत मंगलमय शुभकामना। सब ब्रह्मचारी सुनील भैया, ब्रह्मचारी अजय भैया के लिए मंगलमय शुभकामना। सिद्धार्थ जी, मीनल जी, श्रेष्ठ जी, USA निवासी परदीप, शंकुतला देवी जी, सौरभ जी, जूही जी, नब्धा जी, गंगवाल परिवार किसान की शुभकामना। डॉक्टर स्वाति जी, ज्योति जी, किरण जी, राजकुमार जी, जबलपुर निवासना, श्रीमती सुशीला जी, नेमीचंद जी, संगीता जी, राजेश जी, अर्जित जी, अर्पित जी, अर्चिता जी, समस्त चंद्र वस्त्रालय परिवार ललितपुर निवासना, मोहनलाल जी, प्रदीप कुमार जी, सेठी परिवार गुवाहाटी निवासना, शिखरचंद जी, सुशील कुमार जी, अंजना जी, नरेंद्र जी, शुभम जी, श्रद्धा जी, राजा जी, मोंटी, नेहा जी, ललितपुर तालबेहट निवासना, कुलदीप जी, दीप्ति विवाह वर्षगांठ की मंगल में हुकुमचंद जी, चंद्रप्रभा जी, प्रदीप जी, रीनू जी, देविक जी, कनक जी, ऋषिका जी, दिव्या जी, समस्त गुणगांव परिवार, समस्त तीर्थरक्षक, समस्त गोरक्षक, समस्त विधानकर्ता, समस्त बिंदावर्ता परिवार, जिनका जन्मदिन उनकी शुभकामना, जिनकी विवाह वर्षगांठ के समय किसी परिवार रोगी दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल, जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय शांति दें उन समस्त परिवार के लिए मंगल कामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो श्री जन विश्वम स्वाकम शिव का नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दोष दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांति कराय, सर्वविघ्न प्राशनाय, सर्वगपंत विनाशनाय, सर्पर्ग छत्रभद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम राम ह्रीम रूम रवरास्य अवसनम मम सर्वविघ्न शांतिम कुरु कुरु मस तुष्टिम कुरु कुरु मस पुष्टिम कुरु कुरु स्वाहा। मम कामम रति कामम होली कामम क्रोधम पापम भैरम च अग्नि बाह्य भयम सर्व शत्रु विघ्नम सर्वोपसर्गम सर्वविघ्नम राजभयम सर्व दुष्ट भयम सर्व सिंगादि भयम सर्व भयम। सद्दोषव्याधिं डामरं च सर्परमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं केनरोगं फंगसरोग कैंसर रोग लंपी रोग समस्त रोगं च सन्नरमारे यजस्सु गुमहिष्मारे सर्वासिधान विचतो गुल पत्र पुष्प फल मारे राष्ट्रमारे सर्वक्रूर वेताल साकनी डाकनी भयानी सर्वेदनीयम सर्वमोहनीयम सर्वास्तमारे अस्माकं समस्तांधार परिवार की मंगल अशुभ करंजन दुखानी अशुभ करंजन दुखानी अशुभ करंजन दुखानी दुष्टन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भिन्न नहा सिंह निकृत दोषान सराष्ट्रकलीन नागजन दिभानी स्थावर जंगम रसिक सर्पाधिकृत दोषान स्नेहतुक्त दोषान शत्रुमाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं असभ्यस्य दिगंबर जन ज्ञानोदिति छिन्नारीलस्य परिषदार्थं जगत परिषदार्थं समस्त निर्माण ज्ञान सन्न संपन्नार्थं चक्रम विक्रम सत्य तेजो बल सौरभि शांति पूरे पूरे सर जीवानंद सर जनानंद सर्व अभ्यानंद सर्व गोकुलानंद सर्व राजानंद सर्व ग्राम नगर खेट करवट मट्टा पत्ताण संभानंद सर्वानंदनम कुरु कुरु स्वाहा यस् सुखम त्रिशलोकेषु व्याधि वृषं वर्तम अभ्यम छनोगे सहस्रेस्तु विधेयते श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यमारोग्यमस्तु समस्तांतर परिमंगल तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुरुगोत्र धनानि सदा सन्तु सद्धर्म श्रीबलायु आरोग्यैश्वर अभिवृद्धिरस्तु ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्यान वृन्ताणं रं सर्व शांतिं कुरु कुरु स्वाहा आयुर्वल्ली विलासं सकल सुखफलोल्पं धीरं वीरं समुचित कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिदुद्ध प्रतापं कांतिं शांति समाधि वृद्धता जगमाम उत्माम शांतिधारा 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 संपूजकानां प्रतिपालकन तीन्द्र समान तपोधनानं देशस्य राष्ट्र पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। शांतिनाथ श्री मनुष्यनाथ भगवान की जय। भाति शशांक कांत मुच्चैस्ततं स्थगित भानुकर प्रतापम मुक्ता फल प्रकर जाल बिभ्रद शोभम प्रख्यापय स्त्रिजगता परमेश्वरत्वम। ओम ह्रीं अष्टप्रदे छत्रत्रम स्थापयामि। चमर में हाथ लगाएं। कुंदा विदात चल चामर चारु शोभम विभ्राजते तव बपु कल धौत कांतम उच्च शशांक शुचि निर्झर वारि धारे मुच्चैस्तटम सुर गिरे विषात कोमम। ओम ह्रीं अष्टपदे चामरदम स्थापयामि। अर्घंदन षदक्षत पुष्प पुंजै नैवेद्य दीपक शुदोप फल ब्रजैन कर्माष्टक क्रथन भीर मनंत शक्तिं संपूजयामि महषा महषा निधानम। ओम ह्रीं अभिषेकांते वृषवादि वीरंते भ्यनर्पत प्राप्ताय अर्घम निरपामति स्वाहा। हे तीर्थ पाय जिन सोधबली कृतासम सिद्धोस्सिदास भव दुख महागदानम सद्भव्य हज्जनित पंक कवंद कल्पा यूयं जिना सतत शांति करा भवन्तु। ओम ह्रीं अभिषेक शांति दिव्य पुष्पांजलि छिपाम। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।